नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशंकरः नवदेहल्यां मालदीवदेशस्य विदेशमन्त्रिणा मूसा जमीरेण सह मिलितवान्। समागमे डॉक्टर जयशंकरः अवदत् यत् निकटप्रतिवेशिनत्वेन द्वयोः देशयोः सम्बन्धाः परस्परहितेन संवेदनशीलतायाश्च सुदृढाः भविष्यन्ति। भारतीय चिकित्सा संशोधन परिषद ICMR इत्यनेन 24-द्विसहस्रतमस्य वर्षस्य कृते आधुनिकभोजनानुरूपं भारतीयानाम् आहारस्य उन्नतीकरणाय मार्गदर्शिकाः प्रदत्ताः। हैदराबादनगरस्य राष्ट्रीयपोषणसंस्थायाः शोधकार्यकर्तृभिः निर्मिताम् एतां मार्गदर्शिकां विशेषतया जनान् शारीरिकरूपेण सक्रियताम् आचरितुं परामर्शः दत्तः। उत्तराखण्डस्य विश्वप्रसिद्ध केदारनाथ गंगोत्री यमुनोत्री धामानां द्वारम् अद्यारभ्य भक्तानां कृते उद्घाटितं भविष्यति। अनेन सह राज्ये चारधाम यात्रा आरभ्यते। एतानि तीर्थकेन्द्राणि द्वारोद्घाटनस्य शुभावसरे पुष्पैः अलङ्कृतानि सन्ति। प्राप्तवार्तानुसारम् अद्यावधि 22 लक्षाधिकाः भक्ताः चारधाम यात्रायाः कृते पञ्जीकरणं कृतवन्तः। राज्यपालः शिवप्रताप शुक्लः अवदत् यत् वर्तमानपरिप्रेक्ष्ये वर्तमानपरिस्थित्यानुसारं भारतीयसंस्कृतेः दर्शनस्य अवगमनस्य च आवश्यकता वर्तते। भारतं विश्वस्य अग्रभागे आनेतुम् अस्माभिः गौरवपूर्णसंस्कृतौ गर्वः कर्तव्यः। राज्यपालः गुरुवासरे महर्षि दयानंद सरस्वती इत्यस्य 200तमे जयन्त्युपलक्ष्ये भारतीय उच्चाध्ययन संस्थां शिमला द्वारा आयोजितायाः त्रिदिवसीयायाः अन्ताराष्ट्रीयायाः संगोष्ठ्याः उद्घाटने मुख्यातिथिरूपेण संबोधनं कुर्वन् आसीत्। मुख्यमंत्री सुखविंदर सिंह सुक्खु अवदत् यत् हिमाचलप्रदेशस्य विक्रीताः विधायकाः कारागृहं गमिष्यन्ति। अन्वेषणं प्रचलति। तस्य समाप्तेः अनन्तरं महत्प्रकाशनं भविष्यति। तेषु केचन भूतस्कराः, मादकद्रव्यतस्कराः, केचन खननतस्कराः च अभवन्। हिमाचल प्रदेशस्य मंडी संसदीयासनतः कांग्रेसस्य प्रत्याशी विक्रमादित्य सिंहः, कांगड़ातः आनंद शर्मा च गुरुवासरे नामाङ्कनपत्रं कृतवन्तौ। विक्रमादित्यस्य नामाङ्कने मुख्यमंत्री सुखविंदर सिंह सुक्खुः, राज्यप्रभारी राजीव शुक्लः, प्रदेश कांग्रेसस्य अध्यक्षा प्रतिभा सिंहः, पूर्वमंत्री कौल सिंह ठाकुरः, अन्ये च पदाधिकारिणः उपस्थिताः आसन्। इति वार्ताः अधिकविस्ताराय अस्माकम् अन्तर्जालपुटसङ्केतं himsanskrit.com इति पश्यन्तु। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।